मालासुधाकुम्भविबोधमुद्रा विद्याविराजत्करवारिजाताम् अपारकारुण्यसुधाम्बुराशिं श्रीशारदाम्बां प्रणतोऽस्मि नित्यम्। संस्कृतोत्सवः किमर्थम् आचर्यते, अस्य उद्देश्यं किम् इति चेत् अस्मिन् सन्दर्भे संस्कृतस्य महत्त्वम् अस्माभिः मनागिव मनसि आकलनीयम्। संस्कृतविषये अस्माकं श्रद्धा समभिवर्धनीया। संस्कृतस्य प्रचारविषये अस्माभिः इतोपि विशिष्टः प्रयत्नः विधेयः इत्येतत् सर्वं मनसि कृत्य अयं संस्कृतोत्सवः प्रवर्त्यते। संस्कृतभाषायाः महत्त्वम् आदौ अस्माभिर्ज्ञातव्यम्। आसीत् कश्चन अनेहाः यदा सर्वत्रापि सम्पर्कभाषात्वेन संस्कृतभाषैव व्यराजत। अधुना आङ्ग्लभाषा तत्स्थानम् आक्रमीत्। सर्वदेशसम्पर्कभाषात्वेन तत्स्थानम् अनया म्लेच्छभाषया समाक्रान्तं। वस्तुतस्तु इदं स्थानं कस्मिंश्चित् काले अस्मिन् देशे देववाण्या समलङ्कृतमासीत्। अस्मिन् विषये श्रीहर्षकृतनैषधीयचरिते